नमस्तुभ्यं देवप्रणतजनकारुण्यजलधे विधेहि स्वीये मय्यविदुषिदयालेशमनिशम् क्षमस्व स्वामिन्मे सकलमपराधं रघुपते न सन्त्याज्यो राज्ये पितृभिरपराध्यन्नपि शिशुः पिता मे माता मे गुरुरपि च मे बन्धुरपि मे सखा मे स्वामी मे सकलमपि मे त्वं रघुपते त्वदन्यं नो जाने तव चरणपाथो जशपथः त्वमन्तः साक्षी सन्नखिलमपि जानासि भगवन् भवन्तं गायन्ति स्फुटमकुटिलार्थोपनिषदः जगत्सर्वं व्याप्य स्थितमनिशमन्तर्बहिरपि अपि स्थूलस्थूलेष्वणुरणुषु भूत्वा विरहतः तव ध्यातुं को वा जगति महिमानं प्रभवते कुतस्त्वं केन्द्रक्त्वं